अथ षड्विंशोऽध्यायः। श्रीभगवानुवाच अथ ते सम्प्रवक्ष्यामि तत्त्वानां लक्षणं पृथक्। यद्विदित्वा विमुच्येत पुरुषः प्राकृतैर्गुणैः। ज्ञानं निःश्रेयसार्थाय पुरुषस्यात्मदर्शनम्। यदाहुर्वर्णयेतत्ते हृदय ग्रन्थिभेदनम्। अनादिरात्मा पुरुषो निर्गुणः प्रकृतेः परः। प्रत्यग्धामा स्वयं ज्योतिर्विश्वं येन समन्वितम्। स एष प्रकृतिं सूक्ष्मां देवीं गुणमयीं विभुः। यदृच्छयैवोपगताम् अभ्यपद्यत लीलया। गुणैर्विचित्राः सृजतीं सरूपाः प्रकृतिं प्रजाः। विलोक्य मुमुहे सद्यः स इह ज्ञानगुहया। एवं पराभिध्यानेन कर्तृत्वं प्रकृतेः पुमान्। कर्मसु क्रियमाणेषु गुणैरात्मनि मन्यते। तदस्य संसृतिर्बन्धः पारतन्त्र्यं च तत्कृतम्। भवत्यकर्तुरीशस्य साक्षिणो निवृत्तात्मनः। कार्यकारणकर्तृत्वे कारणं प्रकृतिं विदुः। भोक्तृत्वे सुखदुःखानां पुरुषं प्रकृतेः परम्। देवहूतिरुवाच प्रकृतेः पुरुषस्यापि लक्षणं पुरुषोत्तम। ब्रूहि कारणयोरस्य सदसच्च यदात्मकम्। श्रीभगवानुवाच यत्तत्त्रिगुणमव्यक्तं नित्यं सदसदात्मकं। प्रधानं प्रकृतिं प्राहुरविशेषं विशेषवत्। पञ्चभिः पञ्चभिर्ब्रह्म चतुर्भिर्दर्शभिस्तथा। एतच्चतुर्विंशतिकं गणं प्राधानिकं विदुः। महाभूतानि पञ्चैव भूरापोऽग्निर्मरुन्नभः। तन्मात्राणि च तावन्ति गन्धादीनि मतानि मे। इन्द्रियाणि दश श्रोत्रं त्वग्दृग्रसननासिकाः। वाक्करौ चरणौ मेढ्रं पार्युदर्शम उच्यते। मनोबुद्धिरहङ्कारश्चित्तम् इत्यन्तरात्मकम्। चतुर्धा लक्ष्यते भेदो वृत्त्यालक्षणरूपया। एतावानेव सङ्ख्यातो ब्रह्मणः सगुणस्यः। सन्निवेशो मया प्रोक्तो यः कालः पञ्चविंशकः। प्रभावं पौरुषं प्राहुः कालमेके यतो भयम्। अहङ्कारविमूढस्य कर्तुः प्रकृतिमीयुषः। प्रकृतिर्गुणसाम्यस्य निर्विशेषस्य मानवी। चेष्टा यतः स भगवान् काल इत्युपलक्षितः। अन्तः पुरुषरूपेण कालरूपेण यो बहिः। समन्वित्येष सत्त्वानां भगवान् आत्ममायया। दैवात् क्षुभितधर्मिण्यां स्वस्यां यौनौ परः पुमान्। आधत्तवीर्यं सासूत महत्तत्त्वं हिरण्मयम्। विश्वमात्मगतं व्यञ्जन् कूटस्थो जगदङ्कुरः। स्वतेजसापि वत्तीव्र मात्मप्रस्वापनं तमः। यत्तत्सत्त्वगुणं स्वच्छं शान्तं भगवतः पदं। यदाहुर्वासुदेवाख्यं चित्तं तन्महदात्मकम्। स्वच्छत्वम् अविकारित्वं शान्तत्वमिति चेतसः। वृत्तिभिर्लक्षणं प्रोक्तं यथापां प्रकृतिः परा। महत्तत्त्वाद्विकुर्वाणाद् भगवद्वीर्यसम्भवात्। क्रियाशक्तिरहङ्कारस्त्रिविधः समपद्यत। वैकारिकस्तेजसश्च तामसश्च यतो भवः। मनसश्चेन्द्रियाणां च भूतानां महतामपि सहस्रशीर्षं साक्षात् यमनन्तं प्रचक्षते। सङ्कर्षणाख्यं पुरुषं भूतेन्द्रियमनोमयं। कर्तृत्वं करणत्वं च कार्यत्वं चेति लक्षणं। शान्तघोरविमूढत्वम् इति वा स्याद् अहङ्कृतेः। वैकारिकाद्विकुर्वाणान् मनस्तत्त्वमजायत। यत्सङ्कल्पविकल्पाभ्यां वर्तते कामसम्भवः। यद्विदुर्यनिरुद्धाख्यं ऋषिकाणामधीश्वरं। शारदेन्दीवरश्यामं संराध्यं योगिभिः शनैः। तेजसा तु विकुर्वाणाद् बुद्धितत्त्वमभूत्सति। द्रव्यस्फुरणविज्ञानाम् इन्द्रियाणाम् अनुग्रहः। संशयोऽथ विपर्यासो निश्चयः स्मृतिरेव च। स्वाप इत्युच्यते बुद्धिर्लक्षणं वृत्तितः पृथक्। तेजसानीन्द्रियाण्येव क्रियाज्ञानविभागशः। प्राणस्य हि क्रियाशक्तिर्बुद्धिर्विज्ञानशक्तिता। तामसाश्च विकुर्वाणाद् भगवद्वीर्यचोदितात्। शब्दमात्रमभूत्तस्मान् नभः श्रोत्रं तु शब्दगम्। अर्थाश्रयत्वं शब्दस्य द्रष्टुर्लिङ्गत्वमेव च। तन्मात्रत्वं च नभसो लक्षणं कवयो विदुः। भूतानां छिद्रदातृत्वं बहिरन्तरमेव च। प्राणेन्द्रियात्मधिष्ण्यत्वं नभसो वृत्तिलक्षणं। नभसः शब्दतन्मात्रात् कालगत्या विकुर्वतः। स्पर्शो भवत्ततो वायुः त्वक्स्पर्शस्य च सङ्ग्रहः। मृदुत्वं कठिनत्वं च शैत्यम् उष्णत्वमेव च। एतस्पर्शस्य स्पर्शत्वं तन्मात्रत्वं नभस्वतः। चालनं व्यूहनं प्राप्तिर्नेतृत्वं द्रव्यशब्दयोः। सर्वेन्द्रियाणाम् आत्मत्वं वायोः कर्माभिलक्षणम्। वायोश्च स्पर्श तन्मात्राद् रूपं दैवेरितादभूत्। समुत्थितं ततस्तेजश्च
चक्षुरूपोपलम्भनं द्रव्याकृतित्वं गुणता व्यक्तिसंस्थात्वमेव च तेजस्त्वं तेजसहसाध्वी रूपमात्रस्य वृत्तयः द्योतनं पचनं पानम् अदनं हिममर्दनं तेजसो वृत्तयस्त्वेताः शोषणं श्रोत्रिडेव च रूपमात्राद्विकुर्वाणात् तेजसो देवचोदितात् रसमात्रमभूतस्मा दम्भो जिह्वारसग्रह कषायो मधुरस्तिक्तः कट्वं ल इति नैकधा भौतिकानां विकारेण रस एको विभिद्यते क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनोन्दनं तापापनोदो भूयस्त्व मम्भसो वृत्तयस्त्विमाः रसमात्राद्विकुर्वाणाद् अम्भसो दैवचोदितात् गन्धमात्रमभूत्तस्मात् पृथ्वीघ्राणस्तु गन्धगः करम्भपूति सौरभ्य शान्तो ग्राम्लादिभिः पृथक् द्रव्यावयववैषम्याद् गन्ध एको विभिद्यते भावनं ब्रह्मणः स्थानं धारणं सद्विशेषणं सर्वसत्त्वगुणोद्भेदः पृथिवीवृत्तलक्षणं नभो गुणविशेषोऽर्थो यस्य तच्छ्रोत्रमुच्यते वायुर्गुणविशेषोऽर्थो यस्य तत्स्पर्शनं विदुः तेजो गुणविशेषोऽर्थो यस्य तच्चक्षुरुच्यते अम्भो गुणविशेषोऽर्थो यस्य तद्रसनं विदुः भूमेर्गुणविशेषोऽर्थो यस्य स घ्राण उच्यते परस्य दृश्यते धर्मो यः परस्मिन् समन्वयात् अतो विशेषो भावानां भूमावेवोपलक्ष्यते एतान्यसंहत्य यदा महदादीनि सप्त वै कालकर्मगुणोपेतो जगदादीरुपाविशत् ततस्तेनानुविद्धिभ्यो युक्तेभ्योऽण्डमचेतनम् उत्थितं पुरुषो यस्माद् उदतिष्ठदसौ विराट् एतदण्डं विशेषाख्यं क्रमविद्धिर्दशोत्तरैः तोयादिभिः परिवृतं प्रधानेनावृतैर्बहिः यत्र लोकवितानोऽयं रूपं भगवतो हरेः हिरण्मयादण्डकोशाद् उत्थाय सलिलेशयात् तमाविश्य महादेवो बहुधा निर्विभेदकं निर्भिद्यतास्य प्रथमं मुखं वाणी ततोऽभवत् वाण्यावह्निरतो नासे प्राणोतो घ्राण एतयोः घ्राणद्वायुरभिद्येताम् अक्षिणी चक्षुरेतयोः तस्मात् सूर्यो व्यभिद्येतां कर्णौ श्रोत्रं ततो दिशः निर्विभेदविराजस्त्व ग्रोमश्मश्रवादयस्ततः तत ओषधयश्चासन् शेष्णं निर्विभिदे ततः प्रेतस्तस्मादाप आसन् निरभिद्यत वै गुदं गुदादपानोपानाच्च मृत्युर्लोकभयङ्करः हस्तौ च निरभिद्येतां बलं ताभ्यां ततः स्वराट् पादौ च निरभिद्येतां गतिस्ताभ्यां ततो हरिः नाड्यौ स निरभिद्यन्त ताभ्यो लोहितमाभृतं नद्यस्ततः समभवन् उदरं निरभिद्यत श्रुत्पिपासित तस्यातां समुदस्त्वेतयोरभूत् अथास्य हृदयं भिन्नं हृदयान्मन उत्थितं मनसश्चन्द्रमा जातो बुद्धिर्बुद्धेर्गिरां पतिः अहङ्कारस्ततो रुद्रश्चित्तं चैत्यस्ततो भवत् एते इह अभ्युत्थिता देवा नैवास्योत्थापने क्षकन् पुनराविविशुः खानि तमुत्थापयितुं क्रमात् वह्निर्वाचा मुखं भेजे नोदतिष्ठत्तदा विराट् घ्राणेन नासिके वायुर्नोदतिष्ठत्तदा विराट् अक्षिणी चक्षुषादित्यो नोदतिष्ठत्तदा विराट् श्रोत्रेण कर्णौ च दिशो नोदतिष्ठत्तदा विराट् त्वचं रोमभिरोषध्यो नोदतिष्ठत्तदा विराट् रेतसा शुष्णमापस्तु नोदतिष्ठत्तदा विराट् बुधं मृत्युरपानेन नोदतिष्ठत्तदा विराट् हस्तविन्द्रोबलेनैव नोदतिष्ठत्तदा विराट् विष्णुर्गत्यव चरणौ नोदतिष्ठत्तदा विराट् नाडीर्नद्यो लोहितेन नोदतिष्ठत्तदा विराट् श्रोत्रिभ्यामुदरं सिन्धुर्नोदतिष्ठत्तदा विराट् हृदयं मनसा चन्द्रो नोदतिष्ठत्तदा विराट् बुद्ध्या ब्रह्मापि हृदयं नोदतिष्ठत्तदा विराट् रुद्रोऽभिमत्या हृदयं नोदतिष्ठत्तदा विराट् चित्तेन हृदयं चैत्यः क्षेत्रज्ञः प्राविशद्यदा विराट् तदैव पुरुषः सलिलादुदतिष्ठत यथा प्रसुप्तं पुरुषं प्राणेन्द्रियमनोधियः प्रभवन्ति विनायेन नोत्थापयितुमोजसा तमस्मिन् प्रत्यगात्मानं धिया योगप्रवृत्तया भक्त्या विरक्त्या ज्ञानेन विविच्यात्मनि चिन्तयेत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेये तत्त्वसमाम्नाये षड्विंशोऽध्यायः। श्रीकृष्णार्पणमस्तु।